కుబేరో ధనదశ్రీదః రాజరాజో ధనేశ్వరः ధనలక్ష్మీప్రియతమో ధనాఢ్యో ధనికప్రియः దాక్షిణ్యో ధర్మనిరతः దయావంతో దృఢవ్రతः దివ్యలక్షణసంపన్నో దీనార్తిజనరక్షకः ధాన్యలక్ష్మీసమారాధ్యో धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपप्रवः नवनाग समाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणान्वितः याज्ञिको यजनासक्तः यज्ञभृग्यज्ञरक्षकः रामचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्ति समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानः प्रिया साक्ष्या द्विभवश्रीविराजितः अश्ववाहनसुप्रीतो अखिलाण्डप्रवर्तकः अव्ययोच्चनसंप्रीतः अमृतास्वादनप्रियः अलङ्कापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्धाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्ध्यो सुलक्षणः सुलभस्वः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमयज्ञ सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरं श्रीमान् परञ्ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापग्नि तरुणादित्यसन्निभः दाम्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वाखातो वीतभयः अनन्तानन्तसौख्यदः प्रातःकाले पठेन्नित्यं भूत्वा दिने दिने तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम् इति कुबेरस्तोत्रं सम्पूर्णम्।